ప్రత్యంగిరా కవచం. హ్రీం ఓం దేవదేవ మహాదేవ సర్వజ్ఞ కరుణానిధే ప్రత్యంగిరాయాః కవచం సర్వరక్షాకరం క్షూణృణాం జగన్మాంగళికం నాం ప్రసిద్ధం భువనత్రయే సర్వరక్షాకరం నృణాం రహస్యమపి తవయా. శివ ఉవాచ శృణు కళ్యాణి వక్ష్యామి కవచం శత్రునిగ్రహం పరప్రేక్షిత కర్మాణి తత్ర శల్యాదివక్షణం మహాభీక్షారశమనం సర్వకార్యప్రదం నృణాం పరసేనాసమూహే చ రాజ్ఞాముద్దిశ్య మండలాత్ జపమాత్రేణ దేవేశి శమ్య ఉచ్ఛాటనం భవేత్ సర్వతంత్ర ప్రశమనం కారాగృహ విమోచనం క్షయాపస్మార కుష్ఠాది తాపజ్వర నివారణం పుత్రదం ధనదం శ్రీదం పుణ్యదం పాపనాశనం వస్యప్రదం మహాశాక్యాం విశేషాశత్రునాశనం సర్వరక్షాపరం శూన్యగ్రహపీడా వినాశనం బిందుత్రికోణం త్వదా పంచకోణం దళాష్టకం షోడశపత్రవృత్తం మహీ పురేణావృతమంబుజాక్షి లిఖేత్ మనోరంజనమగ్రతోపి యాం యాం పురీం యాతి రిపుప్రయోగాత్ స్వదం నివృత్యా రఘునాథ బీజాత్ మహీపురాత్ పూర్వమేవ త్వాబ్ద్రీంశ పత్రమాలిఖేత్ అంతరే భూపురం లేఖ్యం కోసగ్రే కరాంచమర్లిఖేత్ భద్రకాళీమణుం లేఖ్యం మంద్రం ప్రత్యంగిరాత్మకం భద్రకాళీయుక్తమార్గేణ పూజ్యాం ప్రత్యంగిరాం శివాం రక్తపుష్పైః సమభ్యర్చ్య కవచం జపమాచరేత్ సకృత్ పఠనమాత్రేణ సర్వశత్రూన్ వినాశయేత్ శత్రవశ్చ బాలాయాంతే తస్య దర్శనమాత్రతః మాసమాత్రం జపేద్దేవి సర్వశత్రూన్ వినాశయేత్ యాం కల్పయంతీం భృతీశం రక్షేత్ కాళీ త్వధర్వణీ దక్షేత్ కరాళద్వాజ్ఞేయాం సదా మాం సింహవాహినీ యాం యాం తీశం శతా రక్షతు కశ్చజ్వలాస్వరూపిణీ నైరుత్యాం రక్షేతు సదా మాస్మాం రుచ్రో అణాకచ వారుణ్యాం రక్షేతు మమ ప్రజాం చ పురుషార్థినీ వాయువ్యాం రక్షేతు సదా పాతు ధన్యో మమ అకీలకా కౌబేర్యాం బడబానలా ఈశాన్యాం మే సదా రక్షేత్ వీణాం చ చన్యాజ్ఞనిబర్హయా ఉగ్రాలక్షేద్దాతో బాహే మాయామంత్రస్వరూపిణీ ఊర్ధ్వం కపాలినీ రక్షేచ్ఛం హ్రీం హూం ఫట్ స్వరూపిణీ. अता मे विदिशं रक्षेत् कुरुकुल्ला कपालिनी। ब्रवीत् सिद्धा सदा रक्षेत् दिवारात्रां विरोधिनी। कुरुकुल्लादु मे पुत्रान् बान्धवानुग्रहरूपिणी। ब्रवीतीप्तग्रह रक्षेत् मदा पुत्रां सर्वमातृजान्। स्वभृत्यान्मे सदा रक्षेत् पायात् सा मे पशुधनात्। अजिता मे सदा रक्षेत् अपराजितकामदा। केशं रक्षेत् सदा प्राणी द्विनेत्राकाशराद्रिका। हालं पातु महाक्रूरा वेगकेशिशिरोरुहान्। भ्रुवु मे क्रूरवदना पायाच्चण्डिप्रचण्डिका। श्रोत्रयोर्यगणं पातु तदा मे शङ्खकुण्डला। प्रेतचित्यासनदेवी पायान् नेत्रयुगं मम। मम नासायुगद्वन्द्वं प्रह्रोक्षस्नुमित्रः। कपोलौ मे सदा पातु भृगवच्छावसेधिरे। ऊर्ध्वौष्टं तु सदा पातु ततश्चेव विभूत्या। अधर्वोष्टं सदा पातु आज्ञातस्ते वचो जनः। दन्तपङ्क्तिद्वं पातु ब्रह्मरूपि कराळिणी। वाचं वागीश्वरी रक्षेत् रसनां जननी मम। चुबुकं पातु मे इन्द्राणी तालुवृक्षस्वकेलिका। कर्णस्थानं मम सदा रक्षतां कम्बुकन्धरा। कण्ठध्वनिं सदा पातु नादब्रह्ममयी मम। जठरं नेन्दिरः पुत्री मे वक्षः पातु कान्तिनी। पातु मे भुजयोर्मूलं जातवेदस्वरूपिणी। दक्षिणं मे भुजं पातु सततं काळरात्रिका। वामं भुजं वामकेशी परायन्ती परावती। पातु मे शूर्भ्रूद्वन्द्वं मनस्तत्त्वा प्रीताशति। वाचं वागीश्वरी रक्षयेत् रसनां जननी मम। वज्रेश्वरी तदा पातु प्रक्रोष्टयुगलं मम। मणिद्वयं सदा पातु शत्रुजिकांशया। पायात्करदाराद्वन्द्वं कदम्बवनवासिनी। वामपाण्यङ्गुली पातु हीनस्ति परशासनम्। स्वयपाण्यङ्गुली पातु यदवैशी चतुष्पदे। नाभीं नित्या सदा पातु ज्वाला भैरवरूपिणी। पञ्चाशत्निलया पातु मे पार्श्वयोर्युगनकौबेर्यां बडबानला। ईशान्यां मे सदा रक्षेत् वीणां च चिन्याज्ञनिबर्हया। उग्रा लक्षेद्दातो बाहे मायामन्त्रस्वरूपिणी। ऊर्ध्वं कपालिनी रक्षेच्छं ह्रीं हूं फट् स्वरूपिणी। अता मे विदिशं रक्षेत् कुरुकुल्ला कपालिनी। ब्रवीत् सिद्धा सदा रक्षेत् दिवारात्रां विरोधिनी। कुरुकुल्लादु मे पुत्रान् बान्धवानुग्रहरूपिणी। ब्रवीतीप्तग्रह रक्षेत् मदा पुत्रां सर्वमातृजान्। स्वभृत्यान्मे सदा रक्षेत् पायात् सा मे पशुधनात्। अजिता मे सदा रक्षेत् अपराजितकामदा। केशं रक्षेत् सदा प्राणी द्विनेत्राकाशराद्रिका। हालं पातु महाक्रूरा वेगकेशिशिरोरुहान्। भ्रुवमे क्रूरवदना पायाच्चण्डिप्रचण्डिका। श्रोत्रयोर्यगणं पातु तदा मे शङ्खकुण्डला। प्रेतचित्यासनदेवी पायान् नेत्रयुगं मम। मम नासायुगद्वन्द्वं प्रह्रोक्षस्नुमित्रः। कपोलौ मे सदा पातु भृगवच्छावसेधिरे। ऊर्ध्वौष्टं तु सदा पातु ततश्चेव विभूत्या। अधर्वोष्टं सदा पातु आज्ञातस्ते वचो जनः। दन्तपङ्क्तिद्वं पातु ब्रह्मरूपि कराळिणी। वाचं वागीश्वरी रक्षेत् रसनां जननी मम। चुबुकं पातु मे इन्द्राणी तालुवृक्षस्वकेलिका। कर्णस्थानं मम सदा रक्षतां कम्बुकन्धरा। कण्ठध्वनिं सदा पातु नादब्रह्ममयी मम। जठरं नेन्दिरः पुत्री मे वक्षः पातु कान्तिनी। पातु मे भुजयोर्मूलं जातवेदस्वरूपिणी। दक्षिणं मे भुजं पातु सततं काळरात्रिका। वामं भुजं वामकेशी परायन्ती परावती। पातु मे शूर्भ्रूर्द्वन्द्वं मनस्तत्त्वा प्रीताशति। वाचं वागीश्वरी रक्षयेत् रसनां जननी मम। वज्रेश्वरी तदा पातु प्रक्रोष्टयुगलं मम। मणिद्वयं सदा पातु शत्रुजिकांशया। पायात्करदाराद्वन्द्वं कदम्बवनवासिनी। वामपाण्यङ्गुली पातु हीनस्ति परशासनम्। स्वयपाण्यङ्गुली पातु यदवैशी चतुष्पदे। नाभीं नित्या सदा पातु ज्वाला भैरवरूपिणी। पञ्चाशत्निलया पातु मे पार्श्वयोर्युगम्। पृष्ठं प्रज्ञेश्वरी पातु कटिं स्वस्तनितम्बिनी। गुह्या आनन्दरूपाव्या कण्ठं ब्रह्माण्डनायकी। पायान्मम बुधस्थानान् इन्दुमौली मनश्चुपा। बीजं मम सदा पातु दुर्गा दुर्गार्तिहारिणी। ऊरु मे पातु शान्ता तात्मद्वयं प्रत्यच्यस्लं मृद्यवे। वाणी दुर्गा सदा पातु जानुनी वनवासिनी। जङ्घाकण्ठद्वयं पातु यस्य जामीशपातिनाः। गुल्फयोर्युगं पातु योऽस्मान् द्वेष्टिवतस्वतम्। पदन्वन्द्वं सदा वियान्। मे पद्मा विस्वार्य तच्चितः। कपिप्रेहि सह प्राक्षा पादयोर्युगळं मम पायान्मम पदद्वन्द्वं वगण्णह्नि शिवग्रहम्। सर्वाङ्गं पातु वाणीया सर्वप्रकृतिरूपिणी मन्त्रं प्रत्यङ्गिरा कृत्या कृत्या च सुगृदो पराभिक्षारा कृत्यात्मा शमितं जातवेदशम्। प्रप्रेतशल्यात्मेदमितो नाशयामसि वृक्षातिप्रतिरूपात्मा शिवं दक्षिणदस्मृति। अभयं सततं पश्यात् वक्त्रवुत्तरदो गृहे भूमिप्रेतपिशाच्यान् प्रेषितान् जाहि माम् भूतप्रेतपिशाचादि परतन्त्रविनाशिनी पराभिचारशमनी धारणात् सर्वसिद्धिदम्। भूर्जपत्रे स्वर्णपत्रे लिखित्वा धारयेत्यति सर्वसिद्धिमवाप्नोति सर्वत्र विजयी भवेत्। एकवृत्तिं जपेद्देवी सर्वरुज्यपता भवेत्। भद्रकाली प्रसन्ना भूताधिष्ठफला भवेत्। पन्तिग्रेशप्ररात्रं चोरे द्रव्ये च राष्ट्रकम्। महाज्वरे सप्तरात्रम् उच्चाटने मासमातृका महाव्याधिनिवृत्तिस्या मण्डलं जपमाचरेत्। पुत्रकार्ये मासमात्रं महाशत्रुत्वमण्डलात् युक्तकार्ये मण्डलं स्वाध्यार्यं सर्वेषु कर्मसु। अस्मिन् यज्ञे शवावाह्या रक्तपुष्पः समर्चयेत्। नत्वा न कर्तुमर्हसि इषुरूपे गृहात् सदा। सात्तालये सक्षुष्वते स्वगृहे गेहिणी स्थले निगनेत्यम् ईतरिष्यति ततत्तं प्राप्यासु मे। मासोऽशिष्टश्च द्विपदमेव किञ्चिच्चतुष्पदम् माज्ञातिरनुजानस्यान् माशावेशि प्रवेशिनः। बले स्वप्नस्थले रक्षेत् यो मे पापं चिकित्सति। आपादमस्तकं रक्षेत्तु मेव प्रतिदावतु। प्रतिशरप्रतिकावतु कुमारा इव भ्रुतृग्रहान्। मूर्तान् वेचां स्फोटयवदां येषां कुले कहि। यो मनसा वाचा यच्च पापं चिकित्सति तत्सर्वं रक्षसां देवी जहि शत्रूं दशता मम। कट्पज्जहि महाकृत्ये विधूमाग्निसमप्रवे। देवदेवी महादेवी शत्रून् विनाशया। त्रिकालं रक्षणां देवी पठतां पापनाशनम्। सर्वशत्रुक्षयकरं सर्वव्याधिविनाशनम्। इदं तु कवचं ज्ञात्वा जपेत् प्रत्यङ्गिरारुचम्। सदलक्षं प्रजस्त्वापि तस्य विद्यां सिद्ध्यति। मन्त्रस्वरूपा कवचम् एककालं पठेद्यति। भद्रकाली प्रसन्नात्मा सर्वाभीष्टं तथापि। महाबन्धो महारोहि महागिरन्त्यादिपीडने। कवचं प्रथमं जप्त्वा पश्चाद्रुगजपमाचरेत्। पक्षमात्रा सर्वरोगा नश्यन्ति एव हि निश्चयम्। महाधनप्रदं पुंसां महादुःस्वप्ननाशनम्। सर्वमङ्गलदं नित्यं वाञ्छितार्थफलप्रदम्। कृत्यातिप्रोक्षिते करस्ते पुरस्ताद्याहायात्यति। प्रेक्षितं प्राप्य जाटिति विनाशं प्रत्तातिः। सकृशोक्तविधानेन प्रतिष्ठाप्य हितासनम्। त्रिकोणकुण्टेशावाह्य षोडशैर्वुपचारतः। यो मे शुरोति मन्त्रेण कट्पटजिहीति मन्त्रतः। हूनेतैयुतमन्त्रेण यन्त्रस्य पुरतो द्विः। शाणादावेशमाप्नोति भूतग्रस्तकळेबरे। विपीतकमशामार्कं विषवृषसमुद्भवम्। कुलूसीं विकदं कान्तमं कोलं निम्बवृक्षकम्। त्रिकटं शाक्षपं चिक्रुं लशुनं रामगम्बलम्। पञ्चचरुपिषु सम्पाद्या आचार्यचकितशुचिः। धनमेव सहस्रं तु हानेत्यतिसमाहितः। सशत्रुमित्रपुत्रादियुक्तो यमपुरीं रजेत्। शत्रुकृत्ये चैवमेव हूणेत्यादिसमाहिता। सशत्रुमित्रपुत्रादियुक्तो यमपुरीं रजेत्। ब्रह्माभिरक्षितुं नैव शक्यः प्रीतिनिवर्धना। महत्कार्यसमायोगे एवमेवं साचरेत्। तत्कार्यं सभवं प्राप्य वाञ्छितान् लभेत् सूतिः। इदं रहस्यं देवेशीं मन्त्रयुक्तं तवाङ्गे। शिष्याया भक्तियुक्ताया वक्तव्यं नान्मे वहि। निकुम्बला इन्दिरजिता कृतं जयरिपुक्षयेत्। श्रीप्रत्यङ्गिरा कवचं सम्पूर्णम्।